श्रीविष्णु षोडशनामस्तोत्रम् श्रीविष्णोः षोडशनामस्तोत्रं सदा सञ्चितयेद्विष्णुं भोजने च जनार्दनं शयने पद्मनाभं च स्त्रीसङ्गे पुरुषोत्तमं नारायणं च प्राणं ते श्रीधरं प्रियसङ्गमे संग्रामे चक्रपाणिं च प्रवेशे तु त्रिविक्रमम् आयासे वामनं चैव सर्वसौख्ये च माधवं नारसिंहं महारण्ये श्रीरामं सर्वकर्मणि दुःस्वप्ने स्मर गोविन्दं भये च मधुसूदनं जलमध्ये तु वाराहं पावके जलशायिनम् एवं षोडशनामानि सर्वदा यः पठेन्नरः चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्राणां फलमाप्नोति मानवः इति श्रीवायुपुराणे श्रीविष्णोः षोडशनामस्तोत्रं सम्पूर्णं सन्मङ्गलानि भवन्तु।